ओम श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिर्हृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथिताः सूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चमे पाठे तत्र वयं सर्वादौ चूर्णप्रेरणे इति धातुं पठितवन्तः। ततः विगतपाठे यः धातुः पठितः वर्णप्रेरणे तद्विषये सः धातुः वर्णनार्थे अपि भवति इत्यपि पठितवन्तः। ततः प्रथप्रख्याने इति धातुः पठितः। प्रथप्रख्याने इति धातोः पठनसमये काचित् विशिष्टा व्यवस्था लुङ्लकारे पठिता। अतः स्मृद्रुत्वरप्रथमृदस्तृस्पशाम् इति सूत्रम् अस्य अर्थः दृष्टः यत् स्मृ इत्यादीनाम् अभ्यासस्य अकारः अन्तादेशः स्यात् चङ्परेणौ इति इत्वस्य अयम् अपवादः भवति। अतः अपप्रथत् इत्यादीनि रूपाणि तत्र साधितानि। ततः पृथप्रक्षेपे इति धातुः पठितः। अत्रापि कश्चन विशेषः उर्त् इत्यनेन सूत्रेण पठितः। उपधायाः ऋवर्णस्य स्थाने ऋत् स्यात् चङ्परेणौ इति अस्य सूत्रस्य अर्थः दृष्टः। ततः तत्र शम्बसम्बन्धने इति धातुः पठितः। शम्ब इत्यपि भवति इत्यपि तत्र पठितं, नाम सम्बन्धनार्थे एव। पुनः अत्र पाठभेदः साम्ब इत्येवं रीत्यापि वर्तते। पुनः भक्ष अदने इति धातुः अपि पठितः। गतपाठः पञ्चमः पाठः प्रवृत्तः। अस्य पाठस्य अन्ते अस्माभिः याः पङ्क्तयः पठिताः ताः एकवारं पठामः। अपपर्थत् इति अपपर्थदिति इति उक्तवान्। तदनन्तरम् उक्तवान् ऋत्वाभावपक्षे दुर्वचने अचीति निषेधात् गुणात् पराग् द्वित्वे उरदत्वे हलादिशेषे ऋकारस्य णिचमाश्रित्य गुणेरपरत्वे अपपर्थदित्यत्र लघुपरकत्वाभावेन सन्वत्वविरहाद् इत्वदीर्घौ नेति भावः इति तत्र अस्माभिः पठितं। तदनन्तरं तत्र अन्तिमः धातुः भक्ष इति पठितः इति तु उक्तमेव। ततः अधुना तावत् अस्माकं क्रमे चुरादिप्रकरणस्यास्य षष्ठः पाठः आरब्धः भवति। षष्ठस्य अस्य पाठस्य आरम्भः अस्माभिः अग्रिमधातोः पठनेन क्रियते। स चायं धातुः वर्तते कुट्टच्छेदनभर्त्सनयोः इति। एवं खलु छेदनार्थे अपि च भर्त्सनार्थे नाम निन्दाविशेषः, तस्मिन् अर्थे अयं धातुः भवति। तत्र मूले पूरणे इत्येके इत्यपि उक्तम्। एकं रूपं प्रदत्तं वर्तते कुट्टयति इति। अन्यानि सर्वाणि रूपाणि वयमत्र वदेम। लटि परस्मैपदे कुट्टयति कुट्टयतः कुट्टयन्ति कुट्टयसि कुट्टयत्थः कुट्टयथ कुट्टयामि कुट्टयावः कुट्टयामः। आत्मनेपदपक्षे कुट्टयते कुट्टयेते कुट्टयन्ते कुट्टयसे कुट्टयेथे कुट्टयध्वे कुट्टये कुट्टयावहे कुट्टयामहे। लिट्लकारे
परस्मैपदपक्षे तत्र आम् कुट्टयाञ्चकार कुट्टयाञ्चक्रतुः कुट्टयान् चक्रुः कुट्टयान् चकार नैव कुट्टयान् चकर्थ कुट्टयान् चक्रथुः कुट्टयान् चक्र कुट्टयान् चकार कुट्टयान् चकर कुट्टयान् चकृव कुट्टयान् चकृम भुवः अनुप्रयोगे कुट्टयां बभूव कुट्टयां बभूवतुः कुट्टयां बभूवुः कुट्टयां बभूविथ कुट्टयां बभूवथुः कुट्टयां बभूव कुट्टयां बभूव कुट्टयां बभूविव कुट्टयां बभूविम असः अनुप्रयोगे कुट्टयामास कुट्टयामासतुः कुट्टयामासुः कुट्टयामासिथ कुट्टयामासथुः कुट्टयामास कुट्टयामास कुट्टयामासिव कुट्टयामासिम लुटि परस्मैपदपक्षे कुट्टयिता कुट्टयितारौ कुट्टयितारः कुट्टयितासि कुट्टयितास्थः कुट्टयितास्थः कुट्टयितास्मि कुट्टयितास्वः कुट्टयितास्मः आत्मनेपदपक्षे कुट्टयिता नैव मया लेटि आत्मनेपदपक्षे रूपाणि नोक्तानि खलु तानि अपि वदामि कुट्टयाञ्चक्रे कुट्टयाञ्चक्राते कुट्टयाञ्चक्रिरे कुट्टयाञ्चक्रिषे कुट्टयाञ्चक्राथे कुट्टयाञ्चक्रिढ्वे कुट्टयाञ्चक्रे कुट्टयाञ्चक्रिवहे कुट्टयाञ्चक्रिमहे ततः आत्मनेपदपक्षे लुटि लुटि परस्मैपदपक्षे उक्तानि खलु इदानीम् आत्मनेपदपक्षे कथयामः कुट्टयिता कुट्टयितारौ कुट्टयितारः कुट्टयितासे कुट्टयितासाथे कुट्टयिताद्वे कुट्टयिताहे कुट्टयितास्वहे कुट्टयितास्महे तदनन्तरं लृटि परस्मैपदपक्षे कुट्टयिष्यति कुट्टयिष्यतः कुट्टयिष्यन्ति कुट्टयिष्यसि कुट्टयिष्यथः कुट्टयिष्यथ कुट्टयिष्यामि कुट्टयिष्यावः कुट्टयिष्यामः आत्मनेपदपक्षे कुट्टयिष्यते कुट्टयिष्येते कुट्टयिष्यन्ते कुट्टयिष्यसे कुट्टयिष्येथे कुट्टयिष्यध्वे कुट्टयिष्ये कुट्टयिष्यावहे कुट्टयिष्यामहे लोटि परस्मैपदपक्षे कुट्टयतु कुट्टयतात् कुट्टयतां कुट्टयन्तु कुट्टय कुट्टयतात् कुट्टयतं कुट्टयत कुट्टयानि कुट्टयाव कुट्टयाम आत्मनेपदपक्षे कुट्टयतां कुट्टयेतां कुट्टयन्तां कुट्टयस्व कुट्टयेथां कुट्टयध्वं कुट्टयेः नैव कुट्टयै कुट्टयावहै कुट्टयामहै लङि परस्मैपदपक्षे अकुट्टयत् अकुट्टयेताम् नैव अकुट्टयत् अकुट्टयताम् अकुट्टयन् अकुट्टयः अकुट्टयतम् अकुट्टयत अकुट्टयम् अकुट्टयाव अकुट्टयाम आत्मनेपदपक्षे अकुट्टयत अकुट्टयेताम् अकुट्टयन्त अकुट्टयथाः अकुट्टयेथाम् अकुट्टयध्वम् अकुट्टये अकुट्टयावहि अकुट्टयामहि विधिलिङि परस्मैपदपक्षे कुट्टयेत् कुट्टयेतां कुट्टयेयुः कुट्टयेः कुट्टयेतं कुट्टयेत कुट्टयेयं कुट्टयेव कुट्टयेम आत्मनेपदपक्षे कुट्टयेत कुट्टयेयातां कुट्टयेरन् कुट्टयेथाः कुट्टयेयाथां कुट्टयेध्वं कुट्टयेय कुट्टयेवहि कुट्टयेमहि आशीर्लिङ्गि परस्मैपदपक्षे कुट्यात् कुट्यास्तां कुट्यासुः कुट्याः कुट्यास्तं कुट्यास्त कुट्यासं कुट्यास्व कुट्यास्म ततः आत्मनेपदपक्षे कुट्टैशीष्ट कुट्टैषीयास्तां कुट्टैषीरन् कुट्टैशीष्ठाः कुट्टैषीयास्थां कुट्टैषीढ्वं कुट्टैषीय कुट्टैषीवहि कुट्टैषीमहि ततः परस्मैपदपक्षे लुङि अचुकुट्टत् अचुकुट्टताम् अचुकुट्टन् अचुकुट्टः अचुकुट्टतम् अचुकुट्टत अचुकुट्टम् अचुकुट्टाव अचुकुट्टाम आत्मनेपदपक्षे अचुकुट्टत अचुकुट्टेताम् अचुकुट्टन्त अचुकुट्टथाः अचुकुट्टेथाम् अचुकुट्टध्वम् अचुकुट्टे अचुकुट्टावहि अचुकुट्टामहि लृङ्लकारे परस्मैपदपक्षे अकुट्टिष्यत् अकुट्टिष्यत् अकुट्टिष्यताम् अकुट्टिष्यन् अकुट्टिष्यः अकुट्टिष्यतम् अकुट्टिष्यत अकुट्टिष्यम् अकुट्टिष्याव अकुट्टिष्याम आत्मनेपदपक्षे अकुट्टिष्यत अकुट्टिष्येताम् अकुट्टिष्यन्त अकुट्टिष्यथाः अकुट्टिष्येथाम् अकुट्टिष्यध्वम् अकुट्टिष्ये अकुट्टिष्यावहि अकुट्टिष्यामहि इति इमानि रूपाणि कुट् इति धातोः भवन्ति पुट्ट चुट्ट अल्पी भावे इत्यस्ति
अग्रे धातुद्वयं तत्रापि आदौ यः पुट्ट इति धातुः अस्ति अल्पिभावार्थे तस्य रूपाणि वदामः। एवं खलु तत्र आम् लटि परस्मैपदपक्षे पुट्टयति पुट्टयतः पुट्टयन्ति पुट्टयसि पुट्टयथः पुट्टयथः पुट्टयामि पुट्टयावः पुट्टयामः। आत्मनेपदपक्षे एवं पुट्टयते पुट्टयेते पुट्टयन्ते पुट्टयसे पुट्टयेथे पुट्टयध्वे पुट्टये पुट्टयावहे पुट्टयामहे। इदानीं लिट् लकारे परस्मैपदपक्षे पुट्टयाञ्चकार पुट्टयाञ्चक्रतुः पुट्टयाञ्चक्रुः पुट्टयाञ्चकर्थ पुट्टयाञ्चक्रतुः पुट्टयाञ्चक्र पुट्टयाञ्चकार पुट्टयाञ्चकर पुट्टयाञ्चकृव पुट्टयाञ्चकृम। भुवः अनुप्रयोगे पुट्टयाञ्चकार पुट्टयाञ्चक्रतुः पुट्टयाञ्चक्रुः पुट्टयाञ्चकर्थ पुट्टयाञ्चक्रतुः पुट्टयाञ्चक्र पुट्टयाञ्चकार पुट्टयाञ्चकर पुट्टयाञ्चकृव पुट्टयाञ्चकृम। क्षन्तव्यः भुवः अनुप्रयोगे वक्तव्यानि खलु मया पुनः क्रियाः अनुप्रयोगे उक्तानि। अस्तु पुट्टयां बभूव पुट्टयां बभूवतुः पुट्टयां बभूवुः पुट्टयां बभूविथ पुट्टयां बभूवथुः पुट्टयां बभूव पुट्टयां बभूव पुट्टयां बभूविव पुट्टयां बभूविम। असः अनुप्रयोगे पुट्टयामास पुट्टयामासतुः पुट्टयामासुः पुट्टयामासिथ पुट्टयामासथुः पुट्टयामास पुट्टयामास पुट्टयामासिव पुट्टयामासिम। तदनन्तरं क्रियः अनुप्रयोगे आत्मनेपदे पुट्टयाञ्चक्रे पुट्टयाञ्चक्राते पुट्टयाञ्चक्रिरे पुट्टयाञ्चक्रुषे पुट्टयाञ्चक्राथे पुट्टयाञ्चकृड्भे पुट्टयाञ्चक्रे पुट्टयाञ्चकृवहे पुट्टयाञ्चकृमहे इति इमानि रूपाणि भवन्ति। ततः अग्रे अस्ति लुट् लकारः। तत्रापि परस्मैपदे पुट्टयिता पुट्टयितारौ पुट्टयितारः पुट्टयितासि पुट्टयितास्थः पुट्टयितास्थः पुट्टयितास्मि पुट्टयितास्वः पुट्टयितास्मः। आत्मनेपदपक्षे पुट्टयिता पुट्टयितारौ पुट्टयितारः पुट्टयितासे पुट्टयितासाथे पुट्टयिताध्वे पुट्टयिताहे पुट्टयितास्वहे पुट्टयितास्महे। लृटि परस्मैपदपक्षे पुट्टयिष्यति पुट्टयिष्यतः पुट्टयिष्यन्ति पुट्टयिष्यसि पुट्टयिष्यथः पुट्टयिष्यथः पुट्टयिष्यामि पुट्टयिष्यावः पुट्टयिष्यामः। लृट् लकारे आत्मनेपदपक्षे कुट्टिष्यते कुट्टिष्येते कुट्टिष्यन्ते कुट्टिष्यसे कुट्टिष्येथे कुट्टिष्यध्वे कुट्टिष्ये कुट्टिष्यावहे कुट्टिष्यामहे। लोटि परस्मैपदपक्षे कुट्टयतु कुट्टयतात् कुट्टयतां कुट्टयन्तु कुट्टय कुट्टयतात् कुट्टयतं कुट्टयत कुट्टयानि कुट्टयाव कुट्टयाम। आत्मनेपदपक्षे कुट्टयतां कुट्टयेतां कुट्टयन्तां कुट्टयस्व कुट्टयेथां कुट्टयध्वं कुट्टयै कुट्टयावहै कुट्टयामहै। लङि परस्मैपदपक्षे अकुट्टयत् अकुट्टयत् अकुट्टयताम् अकुट्टयन् अकुट्टयः अकुट्टयतम् अकुट्टयत अकुट्टयम् अकुट्टयाव अकुट्टयाम। आत्मनेपदपक्षे अकुट्टयत अकुट्टयेताम् अकुट्टयन्त अकुट्टयथाः अकुट्टयेथाम् अकुट्टयध्वम् अकुट्टये अकुट्टयावहि अकुट्टयामहि। विधिलिङि परस्मैपदपक्षे कुट्टयेत् कुट्टयेतां कुट्टयेयुः कुट्टयेः कुट्टयेतं कुट्टयेत कुट्टयेयं कुट्टयेव कुट्टयेम। आत्मनेपदपक्षे कुट्टयेत कुट्टयेयातां कुट्टयेरन् कुट्टयेथाः कुट्टयेयाथां कुट्टयेध्वं कुट्टयेय कुट्टयेवहि कुट्टयेमहि। आशीर्लिङि परस्मैपदपक्षे कुट्यात् कुट्यास्तां कुट्यासुः कुट्याः कुट्यास्तं कुट्यास्ता कुट्यासं कुट्यास्व कुट्यास्म। आत्मनेपदपक्षे कुट्टयिशीष्ट कुट्टयिषीयास्तां कुट्टयिषीरन् कुट्टयिशीष्ठाः कुट्टयिषीयास्थां कुट्टयिषीढ्वं कुट्टयिषीय कुट्टयिषीवहि कुट्टयिषीमहि। लुङ्लकारे परस्मैपदपक्षे अचुकुट्टत् अचुकुट्टताम् अचुकुट्टन् अचुकुट्टः अचुकुट्टतम् अचुकुट्टत अचुकुट्टम् अचुकुट्टाव अचुकुट्टाम। आत्मनेपदपक्षे अचुकुट्टत अचुकुट्टेताम् अचुकुट्टन्त अचुकुट्टथाः अचुकुट्टेथाम् अचुकुट्टध्वम् अचुकुट्टे अचुकुट्टावहि अचुकुट्टामहि। लृङि परस्मैपदपक्षे अकुट्टयिष्यत् एवं लुङि उक्तानि खलु। आम् इदानीं लृङ् अस्ति परस्मैपदपक्षे अकुट्टयिष्यत् अकुट्टयिष्यताम् अकुट्टयिष्यन् अकुट्टयिष्यः अकुट्टयिष्यतम् अकुट्टयिष्यत अकुट्टयिष्यम् अकुट्टयिष्याव अकुट्टयिष्याम। आत्मनेपदपक्षे
अकुट्टयिष्यत अकुट्टयिष्येताम् अकुट्टयिष्यन्त अकुट्टयिष्यथाः अकुट्टयिष्येथाम् अकुट्टयिष्यध्वम् अकुट्टयिष्ये अकुट्टयिष्यावहि अकुट्टयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे चुट्ट इति सन्ति। मया मध्ये रूपाणि मिश्रितानि वा इति। कुट्टधातोः तु पूर्वमुक्तानि, पुट् इति धातोः पुट् इत्यस्य उच्यमानानि आसन् खलु। अस्तु अस्तु, क्षन्तव्यः। पुनः लृटः आरभ्य वदामि। पुट्टयिष्यति पुट्टयिष्यतः पुट्टयिष्यन्ति पुट्टयिष्यसि पुट्टयिष्यथः पुट्टयिष्यथः पुट्टयिष्यामि पुट्टयिष्यावः पुट्टयिष्यामः आत्मनेपदपक्षे पुट्टयिष्यते पुट्टयिष्येते पुट्टयिष्यन्ते पुट्टयिष्यसे पुट्टयिष्येथे पुट्टयिष्यध्वे पुट्टयिष्ये पुट्टयिष्यावहे पुट्टयिष्यामहे लोटि परस्मैपदपक्षे पुट्टयतु पुट्टयतात् पुट्टयतां पुट्टयन्तु पुट्टयतात् पुट्टयतं पुट्टयत पुट्टयानि पुट्टयाव पुट्टयाम आत्मनेपदपक्षे पुट्टयतां पुट्टयेतां पुट्टयन्तां पुट्टयस्व पुट्टयेथां पुट्टयध्वं पुट्टयै पुट्टयावहै पुट्टयामहै लङि परस्मैपदपक्षे अपुट्टयत् अपुट्टयताम् अपुट्टयन् अपुट्टयः अपुट्टयतम् अपुट्टयत अपुट्टयम् अपुट्टयाव अपुट्टयाम आत्मनेपदपक्षे अपुट्टयत अपुट्टयेताम् अपुट्टयन्त अपुट्टयथाः अपुट्टयेथाम् अपुट्टयध्वम् अपुट्टये अपुट्टयावहि अपुट्टयामहे अपुट्टयामहि नैव पुट्टयेत् पुट्टयतां पुट्टयेत् पुट्टयेतां पुट्टयेयुः पुट्टयेः पुट्टयेतं पुट्टयेत पुट्टयेयं पुट्टयेव पुट्टयेम आत्मनेपदपक्षे विधिलिङि पुट्टयेत पुट्टयेयातां पुट्टयेरन् पुट्टयेथाः पुट्टयेयाथां पुट्टयेध्वं पुट्टयेय पुट्टयेवहि पुट्टयेमहि आशीर्लिङि परस्मैपदपक्षे पुट्यात् पुट्यास्तां पुट्यासुः पुट्याः पुट्यास्तं पुट्यास्त पुट्यासं पुट्यास्व पुट्यास्म आत्मनेपदपक्षे पुट्टयिशिष्ट पुट्टयिषीयास्तां पुट्टयिषीरन् पुट्टयिषीष्ठाः पुट्टयिषीयास्तां पुट्टयिषीध्वं पुट्टयिषीय पुट्टयिषीवहि पुट्टयिषीमहि लुङि परस्मैपदपक्षे अपपुट्टत् अपपुट्टताम् अपपुट्टन् अपपुट्टः अपपुट्टतम् अपपुट्टत अपपुट्टम् अपपुट्टाव अपपुट्टाम आत्मनेपदपक्षे अपपुट्टत अपपुट्टेताम् अपपुट्टन्त अपपुट्टथाः अपपुट्टेथाम् अपपुट्टध्वम् अपपुट्टे अपपुट्टावहि अपपुट्टामहि लृङि परस्मैपदपक्षे अपुट्टिष्यत् अपुट्टिष्यत् अपुट्टयिष्यत् अपुट्टयिष्यताम् अपुट्टयिष्यन् अपुट्टयिष्यः अपुट्टयिष्यतम् अपुट्टयिष्यत अपुट्टयिष्यम् अपुट्टयिष्याव अपुट्टयिष्याम आत्मनेपदपक्षे अपुट्टयिष्यत अपुट्टयिष्येताम् अपुट्टयिष्यन्त अपुट्टयिष्यथाः अपुट्टयिष्येथाम् अपुट्टयिष्यध्वम् अपुट्टयिष्ये अपुट्टयिष्यावहि अपुट्टयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। ततः अग्रे चुट्ट इति धातुः वर्तते। अल्पीभावे अल्पीभावार्थे अयं धातुः भवति। चुट्ट चुट्ट चुट्टयति चुट्टयतः चुट्टयन्ति चुट्टयसि चुट्टयत्थः चुट्टयथ चुट्टयामि चुट्टयावः चुट्टयामः आत्मनेपदपक्षे चुट्टयते चुट्टयेते चुट्टयन्ते चुट्टयसे चुट्टयेथे चुट्टयध्वे चुट्टये चुट्टयावहे चुट्टयामहे लिटि परस्मैपदपक्षे चुट्टयाञ्चकार चुट्टयाञ्चक्रतुः चुट्टयाञ्चक्रुः चुट्टयाञ्चकर्थ चुट्टयाञ्चक्रतुः चुट्टयाञ्चकार नैव चुट्टयाञ्चक्र चुट्टयाञ्चकार चुट्टयाञ्चकर चुट्टयाञ्चक्रिव चुट्टयाञ्चक्रुम भुवः अनुप्रयोग चुट्टयां बभूव चुट्टयां बभूवतुः चुट्टयां बभूवुः चुट्टयां बभूविथ चुट्टयां बभूवथुः चुट्टयां बभूव चुट्टयां बभूव चुट्टयां बभूविव चुट्टयां बभूविम असः अनुप्रयोगे चुट्टयामास चुट्टयामासतुः चुट्टयामासुः चुट्टयामासिथ चुट्टयामासथुः चुट्टयामास चुट्टयामास चुट्टयामासिव चुट्टयामासिम एवं खलु आत्मनेपदपक्षे चुट्टयाञ्चक्रे चुट्टयाञ्चक्राते चुट्टयाञ्चक्रिरे चुट्टयाञ्चकृषे चुट्टयाञ्चक्राथे चुट्टयाञ्चकृढ्वे चुट्टयाञ्चक्रे चुट्टयाञ्चक्रुवहे चुट्टयाञ्चक्रुमहे लुटि परस्मैपदपक्षे चुट्टयिता चुट्टयितारौ चुट्टयितारः चुट्टयितासि चुट्टयितास्थः चुट्टयितास्थ चुट्टयितास्मि चुट्टयितास्वः चुट्टयितास्मः आत्मनेपदपक्षे चुट्टयिता चुट्टयितारौ चुट्टयितारः चुट्टयितासे चुट्टयितासाथे चुट्टयिताध्वे चुट्टयिताहे चुट्टयितास्वहे चुट्टयितास्महे
लृटि परस्मैपदपक्षे चुट्टयिष्यति चुट्टयिष्यतः चुट्टयिष्यन्ति चुट्टयिष्यसि चुट्टयिष्यथः चुट्टयिष्यथः चुट्टयिष्यामि चुट्टयिष्यावः चुट्टयिष्यामः आत्मनेपदपक्षे चुट्टयिष्यते चुट्टयिष्येते चुट्टयिष्यन्ते चुट्टयिष्यसे चुट्टयिष्येथे चुट्टयिष्यध्वे चुट्टयिष्ये चुट्टयिष्यावहे चुट्टयिष्यामहे लोटि परस्मैपदपक्षे चुट्टयतु चुट्टयतात् चुट्टयतां चुट्टयन्तु चुट्टय चुट्टयतात् चुट्टयतं चुट्टयत चुट्टयानि चुट्टयाव चुट्टयाम आत्मनेपदपक्षे चुट्टयतां चुट्टयेतां चुट्टयन्तां चुट्टयस्व चुट्टयेधां चुट्टयध्वं चुट्टयै चुट्टयावहै चुट्टयामहै लङि परस्मैपदपक्षे अचुट्टयत् अचुट्टयताम् अचुट्टयन् अचुट्टयः अचुट्टयतम् अचुट्टयत अचुट्टयम् अचुट्टयाव अचुट्टयाम आत्मनेपदपक्षे अचुट्टयत अचुट्टयेताम् अचुट्टयन्त अचुट्टयथाः अचुट्टयेधाम् अचुट्टयध्वम् अचुट्टयै अचुट्टये अचुट्टयावहि अचुट्टयामहि विधिनी परस्मैपदपक्षे चुट्टयेत् चुट्टयेतां चुट्टयेयुः चुट्टयेः चुट्टयेतं चुट्टयेत चुट्टयेयं चुट्टयेव चुट्टयेम आत्मनेपदपक्षे चुट्टयेत चुट्टयेयातां चुट्टयेरन् चुट्टयेथाः चुट्टयेयाथां चुट्टयेध्वं चुट्टयेय चुट्टयेवहि चुट्टयेमहि आशीर्लिङ्गि परस्मैपदपक्षे चुट्ट्यात् चुट्ट्यास्तां चुट्ट्यासुः चुट्ट्याः चुट्ट्यास्तं चुट्ट्यास्त चुट्ट्यासं चुट्ट्यास्व चुट्ट्यास्म आत्मनेपदपक्षे चुट्टैषीष्ट चुट्टैषीयास्तां चुट्टैषीरन् चुट्टैषीष्ठाः चुट्टैषीयास्थां चुट्टैषीढ्वं चुट्टैषीय चुट्टैषीवहि चुट्टैषीमहि लुङि परस्मैपदपक्षे अचुचुट्टत् अचुचुट्टताम् अचुचुट्टन् अचुचुट्टः अचुचुट्टतम् अचुचुट्टता अचुचुट्टम् अचुचुट्टाव अचुचुट्टाम आत्मनेपदपक्षे अचुचुट्टता अचुचुट्टेताम् अचुचुट्टन्ता अचुचुट्टथाः अचुचुट्टेथाम् अचुचुट्टध्वम् अचुचुट्टे अचुचुट्टावहि अचुचुट्टामहि लृङि परस्मैपदपक्षे अचुट्टयिष्यत् अचुट्टयिष्यताम् अचुट्टयिष्यन् अचुट्टयिष्यः अचुट्टयिष्यतम् अचुट्टयिष्यत अचुट्टयिष्यम् अचुट्टयिष्याव अचुट्टयिष्याम आत्मनेपदपक्षे अचुट्टयिष्यत अचुट्टयिष्येताम् अचुट्टयिष्यन्त अचुट्टयिष्यथाः अचुट्टयिष्येधाम् अचुट्टयिष्यध्वम् अचुट्टयिष्ये अचुट्टयिष्यावहि अचुट्टयिष्यामहि इति इमानि रूपाणि चुट्टधातोः भवन्ति इदानीम् अग्रे धातुद्वयम् अस्ति अट्टशुट्ट अनादरे अनादरार्थकम् इदं धातुद्वयं भवति तत्र व्याख्याता कथयति अयं दोपधः इति मूले उक्तं खलु अट्टयति इत्युक्त्वा मूले उक्तम् अयं दोपधः कः अट्ट इति एवं खलु नाम मध्ये यः टकारः अस्ति सः ष्टुत्वद्वारा लब्धः वर्तते इति भावः एवं खलु तत्र कथयति मूले अस्तु अयं दोपधः अग्रे व्याख्याता कथयति अट्टधातुरित्यर्थः अग्रे कथयति दकारस्य ष्टुत्वचर्त्वाभ्यां निर्देश इति भावः तथा द ट ठ ड नाम ष्टुत्वद्वारा डकारः लभ्यते तस्य चर्त्वं भवति पुनः टकारः एव आगच्छति इति भावः नाम वस्तुतः धातुः अदृट् इति अस्ति कथयति दोपधत्वस्य प्रयोजनमाह ष्टुत्वस्य इति मूले उच्यते किं ष्टुत्वस्य असिद्धत्वाद् नन्द्राः संयोगादयः इति निषेधः आट्टिटत् इति भवति लुङि विशेषः उच्यते अस्तु एतं विशेषं व्याख्यायां लुङि एव द्रक्ष्यामः ततः प्राक्तनानि रूपाणि कथयामः तर्हि षुट् क्षन्तव्यः षुट् इत्येतस्य पश्चात् वदामः अट्ट इत्येतस्य आदौ कथयामः आं लटि अट्टयति अट्टयतः अट्टयन्ति अट्टयसि अट्टयत्थः अट्टयथ अट्टयामि अट्टयावः अट्टयामः आत्मनेपदपक्षे अट्टयते अट्टयेते अट्टयन्ते अट्टयसे अट्टयेथे अट्टयध्वे अट्टये अट्टयावहे अट्टयामहे विधिनि लिट्लकारे परस्मैपदपक्षे अट्टयाञ्चकार अट्टयान् चक्रतुः अट्टयान् चक्रुः अट्टयान् अट्टयान् चकर्थ अट्टयान् चक्रतुः अट्टयान् चक्र अट्टयान् चक्रुव अट्टयान् अट्टयान् चकार अट्टयान् चकर अट्टयान् चक्रुव अट्टयान् चक्रुम इति इमानि रूपाणि भवन्ति सकर्मकः एषः धातुः अस्तु
भुवः अनुप्रयोगे अट्टयां बभूव अट्टयां बभूवतुः अट्टयां बभूवुः अट्टयां बभूविथ अट्टयां बभूवथुः अट्टयां बभूव अट्टयां बभूव अट्टयां बभूविव अट्टयां बभूविम असः अनुप्रयोगे अट्टयामास अट्टयामासतुः अट्टयामासुः अट्टयामासिथ अट्टयामासथुः अट्टयामास अट्टयामास अट्टयामासिव अट्टयामासिम लुटि नैव लिटि एव आत्मनेपदपक्षे अट्टयान् चक्रे अट्टयान् चक्राते अट्टयान् चक्रिरे अट्टयान् चक्रुषे अट्टयान् चक्राथे अट्टयान् चक्रिड्वे अट्टयान् चक्रे अट्टयान् चक्रुवहे अट्टयान् चक्रुमहे समीचीनं ततः लुटि परस्मैपदपक्षे अट्टयिता अट्टयितारौ अट्टयितारः अट्टयितासि अट्टयितास्थः अट्टयितास्थ अट्टयितास्मि अट्टयितास्वः अट्टयितास्मः आत्मनेपदपक्षे अट्टयिता अट्टयितारौ अट्टयितारः अट्टयितासे अट्टयितास्वहे अट्टयितास्महे अट्टयितासे अट्टयितासाथे अट्टयिताध्वे अट्टयिताहे अट्टयितास्वहे अट्टयितास्महे लृटि परस्मैपदपक्षे अट्टयिष्यति अट्टयिष्यतः अट्टयिष्यन्ति अट्टयिष्यसि अट्टयिष्यथः अट्टयिष्यथ अट्टयिष्यामि अट्टयिष्यावः अट्टयिष्यामः आत्मनेपदपक्षे अट्टयिष्यते अट्टयिष्येते अट्टयिष्यन्ते अट्टयिष्यसे अट्टयिष्येथे अट्टयिष्यध्वे अट्टयिष्ये अट्टयिष्यावहे अट्टयिष्यामहे लोटि परस्मैपदपक्षे अट्टयतु अट्टयतात् अट्टयताम् अट्टयन्तु अट्टय अट्टयतात् अट्टयतम् अट्टयत अट्टयानि अट्टयाव अट्टयाम आत्मनेपदपक्षे अट्टयतु आम् नैव अट्टयताम् अट्टयेताम् अट्टयन्ताम् अट्टयस्व अट्टयेथाम् अट्टयध्वम् अट्टयै अट्टयावहै अट्टयामहि लङि आटश्च नैव आडजादीनाम् आटश्च इति स्मर्तव्यम् आट्टयत् आट्टयताम् आट्टयन् आट्टयः आट्टयताम् आट्टयत आट्टयम् आट्टयाव आट्टयाम आत्मनेपदपक्षे आट्टयत आट्टयेताम् आट्टयन्त आट्टयथाः आट्टयेथाम् आट्टयध्वम् आट्टयै आट्टयावहै आट्टयामहै विधिलिङि परस्मैपदपक्षे अट्टयेत् अट्टयेताम् अट्टयेयुः अट्टयेः अट्टयेतम् अट्टयेत अट्टयेयम् अट्टयेव अट्टयेम आत्मनेपदपक्षे अट्टयेत अट्टयेयाताम् अट्टये नैव अट्टयेत एवम् अट्टयेत अट्टयेयाताम् अट्टयेरन् अट्टयेथाः अट्टयेयाथाम् अट्टयेध्वम् अट्टयेय अट्टयेवहि अट्टयेमहि ततः लुङि नैव लृङि परस्मै नैव आशीर्लिङि परस्मैपदपक्षे अट्यात् अट्यास्ताम् अट्यासुः अट्याः अट्यास्तम् अट्यास्त अट्यासम् अट्यास्व अट्यास्म आत्मनेपदपक्षे अट्टैषीष्ट अट्टैषीयास्ताम् अट्टैषीरन् अट्टैषीष्ठाः अट्टैषीयास्ताम् अट्टैषीड्वम् अट्टैषीय अट्टैषीवहि अट्टैषीमहि एवं खलु इति इमानि रूपाणि अत्र भवन्ति इदानीं लुङि कश्चन विशेषः उच्यमानः अस्ति पठितः एव अस्माभिः मूले ष्टुत्वस्य असिद्धत्वात् नन्द्रासंयोगादयः इति निषेधः अयञ्च निषेधः पूर्वं पठितः अस्ति अस्माभिः अस्तु आट्टिटत् व्याख्याता कथयति तथा च दकारं विहाय टि इत्यस्य द्वित्वे आदट्टिटत् इति स्थिते दस्य ष्टुत्वे तस्य च आट्टिटत् इति रूपं इष्टं सिद्ध्यति स्वाभाविकटोपधत्वे तु नन्द्रासंयोगादयः इति निषेधः भावात् टकारद्वयसहितस्य णिन्तस्य द्वित्वे हलादिशेषेण अभ्यासे प्रथमटकारस्य अनिवृत्तौ आटिट्टत् एवं खलु प्रयोगः कः अपेक्षितः आट्टिटत् आटिट्टत् इति न इति अनिष्टं रूपं स्यात् इति भावः इति उच्यते समीचीनं तर्हि कथं रूपाणि आट्टिटत् आट्टिट्टताम् आट्टिटन् आट्टिटः आट्टिटतम् आट्टिटत आट्टिटम् आट्टिटाव आट्टिटाम आत्मनेपदपक्षे आट्टिटत आट्टिटताम् आट्टिटन् आट्टिटथाः आट्टिटथाः आट्टिटथाम् नैव आट्टिटथाः
आट्टिटेथाम् आट्टिटध्वम् आट्टिटे आट्टिटावहि आट्टिटामहि विधि लृङि परस्मैपदपक्षे आट्टयिष्यत् आट्टयिष्यताम् आट्टयिष्यन् आट्टयिष्यः आट्टयिष्यतम् आट्टयिष्यत आट्टयिष्यम् आट्टयिष्याव आट्टयिष्याम आत्मनेपदपक्षे आट्टयिष्यत आट्टयिष्येताम् आट्टयिष्यन्त आट्टयिष्यथाः आट्टयिष्येथाम् आट्टयिष्यध्वम् आट्टयिष्ये आट्टयिष्यावहि आट्टयिष्यामहि एवं खलु अग्रे शुट्ट इति अस्ति खलु धातु तस्यापि रूपाणि कथयामः शोपदेशः धात्वादेशः सह इत्यनेन सकारः भवति अतः सुट्टयति अयमपि अनादरार्थक एव सुट्टयति सुट्टयतः सुट्टयन्ति सुट्टयसि सुट्टयथः सुट्टयथः सुट्टयामि सुट्टयावः सुट्टयामः आत्मनेपदपक्षे सुट्टयते सुट्टयेते सुट्टयन्ते सुट्टयसे सुट्टयेथे सुट्टयध्वे सुट्टये सुट्टयावहे सुट्टयामहे लिटि परस्मैपदपक्षे सुट्टयाञ्चकार सुट्टयाञ्चक्रतुः सुट्टयाञ्चक्रुः सुट्टयाञ्चकर्थ सुट्टयाञ्चक्रतुः सुट्टयाञ्चकार चक्र सुट्टयाञ्चकार सुट्टयाञ्चकर सुट्टयाञ्चकृप सुट्टयाञ्चकृम भुवः अनुप्रयोगे सुट्टयां बभूव सुट्टयां बभूवतुः सुट्टयां बभूवुः सुट्टयां बभूविथ सुट्टयां बभूवथुः सुट्टयां बभूव सुट्टयां बभूव सुट्टयां बभूविव सुट्टयां बभूविम असः अनुप्रयोगे सुट्टयामास सुट्टयामासतुः सुट्टयामासुः सुट्टयामासिथ सुट्टयामासत्थुः सुट्टयामास सुट्टयामास सुट्टयामासिव मध्यमपुरुषे कथं सुट्टयामासिथ सुट्टयामासथुः सुट्टयामास उत्तमपुरुषे सुट्टयामास सुट्टयामासिव सुट्टयामास सुट्टयामासिव सुट्टयामासिम आत्मनेपदपक्षे सुट्टयाञ्चक्रे सुट्टयाञ्चक्राते सुट्टयाञ्चक्रिरे सुट्टयाञ्चकृषे सुट्टयाञ्चक्राथे सुट्टयाञ्चकृड्वे सुट्टयाञ्चक्रे सुट्टयाञ्चकृवहे सुट्टयाञ्चकृमहे एवं खलु लुटि परस्मैपदपक्षे सुट्टयिता सुट्टयितारौ सुट्टयितारः सुट्टयितासि सुट्टयितास्थः सुट्टयितास्थः सुट्टयितास्थ सुट्टयितास्मि सुट्टयितास्वः सुट्टयितास्मः आत्मनेपदपक्षे सुट्टयिता सुट्टयितारौ सुट्टयितारः सुट्टयितासे सुट्टयितासाथे सुट्टयिताध्वे सुट्टयिताहे सुट्टयितास्वहे सुट्टयितास्महे लृटि सुट्टयिष्यति सुट्टयिष्यतः सुट्टयिष्यन्ति सुट्टयिष्यसि सुट्टयिष्यथः सुट्टयिष्यथ सुट्टयिष्यामि सुट्टयिष्यावः सुट्टयिष्यामः आत्मनेपदपक्षे सुट्टयिष्यते सुट्टयिष्येते सुट्टयिष्यन्ते सुट्टयिष्यसे सुट्टयिष्येथे सुट्टयिष्यध्वे सुट्टयिष्ये सुट्टयिष्यावहे सुट्टयिष्यामहे लोटी परस्मैपदपक्षे सुट्टयतु सुट्टयतात् सुट्टयतां सुट्टयन्तु सुट्टय सुट्टयतात् सुट्टयतं सुट्टयत सुट्टयं सुट्टयानि सुट्टयाव सुट्टयाम आत्मनेपदपक्षे सुट्टयतां सुट्टयेतां सुट्टयन्तां सुट्टयस्व सुट्टयेथां सुट्टयध्वं सुट्टयै सुट्टयावहै सुट्टयामहै लङि परस्मैपदपक्षे असुट्टयत् असुट्टयताम् असुट्टयन् असुट्टयः असुट्टयतम् असुट्टयत असुट्टयम् असुट्टयाव असुट्टयाम आत्मनेपदपक्षे असुट्टयत असुट्टयेताम् असुट्टयन्त असुट्टयथाः असुट्टयेथाम् असुट्टयध्वम् असुट्टये असुट्टयावहि असुट्टयामहि एवं किल ततः विधिलिङि सुट्टयेत् सुट्टये सुट्टयेत् सुट्टयेतां सुट्टयेयुः सुट्टयेः सुट्टयेतं सुट्टयेत सुट्टयेयं सुट्टयेव सुट्टयेम आत्मनेपदपक्षे सुट्टयेत सुट्टयेयातां सुट्टयेरन् सुट्टयेथाः सुट्टयेयाथां सुट्टयेध्वं सुट्टयेय सुट्टयेवहि सुट्टयेमहि ततः आम् आशीर्लिङि परस्मैपदपक्षे सुट्ट्यात् सुट्ट्यास्तां सुट्ट्यासुः सुट्ट्याः सुट्ट्यास्तं सुट्ट्यास्त सुट्ट्यासं सुट्ट्यास्व सुट्ट्यास्म एवं किल ततः आत्मनेपदपक्षे सुट्टैशीष्ट सुट्टैषीयास्तां सुट्टैषीरन् सुट्टैषीष्ठाः सुट्टैषीयास्थां सुट्टैषीढ्वं सुट्टैषीय सुट्टैषीवहि सुट्टैषीमहि
एवं खलु। ततः लुङ्लकारे तत्रापि परस्मैपदपक्षे असुसुट्टत् असुसुट्टताम् असुसुट्टन् असुसुट्टः असुसुट्टतम् असुसुट्टता असुसुट्टम् असुसुट्टाव असुसुट्टाम। आत्मनेपदपक्षे असुसुट्टता असुसुट्टेताम् असुसुट्टन्त असुसुट्टथाः असुसुट्टेथाम् असुसुट्टध्वम् असुसुट्टे असुसुट्टावहि असुसुट्टामहि। एवं खलु। इति इमानि रूपाणि भवन्ति। लृङ्लकारे रूपाणि वक्तव्यानि खलु। तत्रापि परस्मैपदपक्षे असुट्टयिष्यत् असुट्टयिष्यताम् असुट्टयिष्यन् असुट्टयिष्यः असुट्टयिष्यतम् असुट्टयिष्यत असुट्टयिष्यम् असुट्टयिष्याव असुट्टयिष्याम। आत्मनेपदपक्षे असुट्टयिष्यत असुट्टयिष्येताम् असुट्टयिष्यन्त असुट्टयिष्यथाः असुट्टयिष्येथाम् असुट्टयिष्यध्वम् असुट्टयिष्ये असुट्टयिष्यावहि असुट्टयिष्यामहि। इति इमानि रूपाणि एतद्धातुगतानि भवन्ति। लुण्ठस्तेये इति अस्ति अग्रिमः धातुः। अस्य लुण्ठयति इति एकं रूपं प्रदत्तं वर्तते। स्मारयति लुण्ठति इति लुठिस्तेये इति भौवादिकस्य। तच्च पूर्वं पठितमेव अस्ति अस्माभिः। अस्तु, तर्हि लुण्ठयति इत्यादीनि रूपाणि कथयामः। लटि परस्मैपदपक्षे लुण्ठयति लुण्ठयतः लुण्ठयन्ति लुण्ठयसि लुण्ठयथः लुण्ठयथ लुण्ठयामि लुण्ठयावः लुण्ठयामः। आत्मनेपदपक्षे लुण्ठयते लुण्ठयेते लुण्ठयन्ते लुण्ठयसे लुण्ठयेथे लुण्ठयध्वे लुण्ठये लुण्ठयावहे लुण्ठयामहे। लिटि परस्मैपदपक्षे लुण्ठयाञ्चकार लुण्ठयाञ्चक्रतुः लुण्ठयाञ्चक्रुः लुण्ठयाञ्चकर्थ लुण्ठयाञ्चक्रतुः लुण्ठयाञ्चक्र लुण्ठयाञ्चकार लुण्ठयाञ्चकर लुण्ठयाञ्चकृव लुण्ठयाञ्चकृम। लुण्ठयां बभूव भुवः अनुप्रयोगे लुण्ठयां बभूव लुण्ठयां बभूवतुः लुण्ठयां बभूवुः लुण्ठयां बभूविथ लुण्ठयां बभूवथुः लुण्ठयां बभूव लुण्ठयां बभूव लुण्ठयां बभूविव लुण्ठयां बभूविम। असः अनुप्रयोगे लुण्ठयामास लुण्ठयामासतुः लुण्ठयामासुः लुण्ठयामासिथ लुण्ठयामासथुः लुण्ठयामास लुण्ठयामास लुण्ठयामासिव लुण्ठयामासिम। लुण्ठयाञ्चक्रे लुण्ठयाञ्चक्राते लुण्ठयाञ्चक्रिरे लुण्ठयाञ्चक्रुषे लुण्ठयाञ्चक्राथे लुण्ठयाञ्चक्रिढ्वे लुण्ठयाञ्चक्रे लुण्ठयाञ्चक्रुवहे लुण्ठयाञ्चक्रुमहे। ततः लुटि परस्मैपदपक्षे लुण्ठयिता लुण्ठयितारौ लुण्ठयितारः लुण्ठयितासि लुण्ठयितास्थः लुण्ठयितास्थ लुण्ठयितास्मि लुण्ठयितास्वः लुण्ठयितास्मः। आत्मनेपदपक्षे लुण्ठयिता लुण्ठयितारौ लुण्ठयितारः लुण्ठयितासे लुण्ठयितासाथे लुण्ठयिताध्वे लुण्ठयिताहे लुण्ठयितास्वहे लुण्ठयितास्महे। लृटि परस्मैपदपक्षे लुण्ठयिष्यति लुण्ठयिष्यतः लुण्ठयिष्यन्ति लुण्ठयिष्यसि लुण्ठयिष्यत्थः लुण्ठयिष्यथ लुण्ठयिष्यामि लुण्ठयिष्यावः लुण्ठयिष्यामः। आत्मनेपदपक्षे लुण्ठयिष्यते लुण्ठयिष्येते लुण्ठयिष्यन्ते लुण्ठयिष्यसे लुण्ठयिष्येथे लुण्ठयिष्यध्वे लुण्ठयिष्ये लुण्ठयिष्यावहे लुण्ठयिष्यामहे। लोटि परस्मैपदपक्षे लुण्ठयतु लुण्ठयतात् लुण्ठयतां लुण्ठयतां लुण्ठयन्तु लुण्ठय लुण्ठयतात् लुण्ठयतं लुण्ठयत लुण्ठयानि लुण्ठयाव लुण्ठयाम। आत्मनेपदपक्षे लुण्ठयतां लुण्ठयेतां लुण्ठयेतां लुण्ठयन्त लुण्ठयन्तां लुण्ठयस्व लुण्ठयेथां लुण्ठयस्व लुण्ठयेत्
थां लुण्ठयध्वं लुण्ठयै लुण्ठयावहै लुण्ठयामहै। लङि परस्मैपदपक्षे अलुण्ठयत् अलुण्ठयत्ताम् अलुण्ठयन् अलुण्ठयः अलुण्ठयतम् अलुण्ठयत अलुण्ठयम् अलुण्ठयम् अलुण्ठयाव अलुण्ठयाम। आत्मनेपदपक्षे अलुण्ठयत्ता अलुण्ठयेताम् अलुण्ठयन्त अलुण्ठयथाः अलुण्ठयेथाम् अलुण्ठयध्वम् अलुण्ठये अलुण्ठयावहि अलुण्ठयामहि। विधिलिङ्गि परस्मैपदपक्षे लुण्ठयेत लुण्ठयेतां लुण्ठयेयुः लुण्ठयेः लुण्ठयेतं लुण्ठयेत लुण्ठयेयं लुण्ठयेव लुण्ठयेम। आत्मनेपदपक्षे लुण्ठयेत लुण्ठयेयातां लुण्ठयेरन् लुण्ठयेथाः लुण्ठयेयाथां लुण्ठयेध्वं लुण्ठयेय लुण्ठयेवहि लुण्ठयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे लुण्ठ्यात् लुण्ठ्यास्तां लुण्ठ्यासुः लुण्ठ्याः लुण्ठ्यास्तं लुण्ठ्यास्त लुण्ठ्यासं लुण्ठ्यास्व लुण्ठ्यास्म। आत्मनेपदपक्षे लुण्ठयिशीष्ट लुण्ठयिषीयास्तां लुण्ठयिषीरन् लुण्ठयिशीष्ठाः लुण्ठयिषीयास्तां लुण्ठयिषीढ्वं लुण्ठयिषीय लुण्ठयिषीवहि लुण्ठयिषीमहि। ततः लुङि परस्मैपदपक्षे अलुलुण्ठत् अलुलुण्ठताम् अलुलुण्ठन् अलुलुण्ठः अलुलुण्ठतम् अलुलुण्ठत अलुलुण्ठम् अलुलुण्ठाव अलुलुण्ठाम। आत्मनेपदपक्षे अलुलुण्ठत अलुलुण्ठेताम् अलुलुण्ठन्त अलुलुण्ठथाः अलुलुण्ठेथाम् अलुलुण्ठध्वम् अलुलुण्ठे अलुलुण्ठावहि अलुलुण्ठामहि। ततः लृङि परस्मैपदपक्षे अलुण्ठिष्यत् अलुण्ठयिष्यत् अलुण्ठयिष्यताम् अलुण्ठयिष्यन् अलुण्ठयिष्यः अलुण्ठयिष्यतम् अलुण्ठयिष्यत अलुण्ठयिष्यम् अलुण्ठयिष्याव अलुण्ठयिष्याम। आत्मनेपदपक्षे अलुण्ठयिष्यत अलुण्ठयिष्येताम् अलुण्ठयिष्यन्त अलुण्ठयिष्यथाः अलुण्ठयिष्येथाम् अलुण्ठयिष्यध्वम् अलुण्ठयिष्ये अलुण्ठयिष्यावहि अलुण्ठयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। ततः अग्रिमः धातुः द्रष्टव्यः शठ श्वठ असंस्कारगत्योः इति। असंस्कारः संस्कारं न संस्कारः असंस्कारः असंस्कारगत्योः असंस्कारार्थे गत्यर्थे च अयं धातुः भवति। केचनत्र श्वठि इत्यपि पठन्ति। अस्तु, आदौ शठ एतस्य रूपाणि वदामः। तत्र लटि परस्मैपदपक्षे शाठयति शाठयतः शाठयन्ति शाठयसि शाठयथः शाठयथ शाठयामि शाठयावः शाठयामः। आत्मनेपदपक्षे शाठयते शाठयेते शाठयन्ते शाठयसे शाठयेथे शाठयध्वे शाठये शाठयावहे शाठयामहे। लिटि शाठयाञ्चकार शाठयाञ्चक्रतुः शाठयाञ्चक्रुः शाठयाञ्चकर्थ शाठयाञ्चक्रतुः शाठयाञ्चक्र शाठयाञ्चकार शाठयाञ्चकर शाठयाञ्चक्रुव शाठयाञ्चकृम। ततः भुवः अनुप्रयोगे शाठयां बभूव शाठयां बभूवतुः शाठयां बभूवुः शाठयां बभूविथ शाठयां बभूवथुः शाठयां बभूव शाठयां बभूव शाठयां बभूविव शाठयां बभूविम। असः अनुप्रयोगे शाठयामास शाठयामासतुः शाठयामासुः शाठयामासिथ शाठयामासथुः शाठयामास शाठयामास शाठयामासिव शाठयामासिम। लुटि परस्मैपदपक्षे शाठयिता शाठयितारौ शाठयितारः
शाठयितासे शाठयितासाथे नैव शाठयितासि शाठयितास्थः शाठयितास्थ शाठयितास्मि शाठयितास्वः शाठयितास्मि। ततः आत्मनेपदपक्षे शाठयिता शाठयितारौ शाठयितारः शाठयितासे शाठयितासाथे शाठयिताध्वे शाठयिताहे शाठयितास्वहे शाठयितास्महे। लृटि परस्मैपदपक्षे शाठयिष्यति शाठयिष्यतः शाठयिष्यन्ति शाठयिष्यसि शाठयिष्यथः शाठयिष्यथ शाठयिष्यामि शाठयिष्यावः शाठयिष्यामः। आत्मनेपदपक्षे शाठयिष्यते शाठयिष्येते शाठयिष्यन्ते शाठयिष्यसे शाठयिष्येथे शाठयिष्यध्वे शाठयिष्ये शाठयिष्यावहे शाठयिष्यामहे। ततः लोटि परस्मैपदपक्षे शाठयतु शाठयतात् शाठयतां शाठयन्तु शाठय शाठयतात शाठयतं शाठयत शाठयानि शाठयाव शाठयाम। आत्मनेपदपक्षे शाठयतां शाठयेतां शाठयन्तां शाठयस्व शाठयेथां शाठयध्वं शाठयै शाठयावहै शाठयामहै। लङि परस्मैपदपक्षे अशाठयत् अशाठयताम् अशाठयन् अशाठयः अशाठयतम् अशाठयत अशाठयम् अशाठयाव अशाठयाम। आत्मनेपदपक्षे अशाठयत अशाठयेताम् अशाठयन्त अशाठयथाः अशाठयेथाम् अशाठयध्वम् अशाठये अशाठयावहि अशाठयामहि। विधिलिङ्गि परस्मैपदपक्षे शाठयेत् शाठयेयातां शाठयेयुः नैव शाठयेत् शाठयेतां शाठयेयुः शाठयेः शाठयेतं शाठयेत शाठयेयं शाठयेव शाठयेम। आत्मनेपदपक्षे शाठयेत शाठयेयातां शाठयेरन् शाठयेथाः शाठयेयाथां शाठयेध्वं शाठयेय शाठयेवहि शाठयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे शाठ्यात् शाठ्यास्तां शाठ्यास्सुः शाठ्याः शाठ्यास्तं शाठ्यास्त शाठ्यासं शाठ्यास्व शाठ्यास्म। ततः आत्मनेपदपक्षे शाठैशीष्ट शाठैषीयास्तां शाठैषीरन् शाठैषीष्ठाः शाठैषीयास्थां शाठैषीढ्वं शाठैषीय शाठैषीवहि शाठैषीमहि। ततः लुङि परस्मैपदपक्षे अशीषठत् अशीषठताम् अशीषठन् अशीषठः अशीषठतम् अशीषठत अशीषठम् अशीषठाव अशीषठाम अशीषठाम। आत्मनेपदपक्षे अशीषठत अशीषठेताम् अशीषठन्त अशीषठथाः अशीषठेथाम् अशीषठध्वम् अशीषठे अशीषठावहि अशीषठामहि इति लुङ्लकारे रूपाणि भवन्ति। लृङ्लकारे परस्मैपदे अशाठयिष्यत् अशाठयिष्यताम् अशाठयिष्यन् अशाठयिष्यः अशाठयिष्यतम् अशाठयिष्यत अशाठयिष्यम् अशाठयिष्याव अशाठयिष्याम। आत्मनेपदपक्षे अशाठयिष्यत अशाठयिष्येताम् अशाठयिष्यन्त अशाठयिष्यथाः अशाठयिष्येथाम् अशाठयिष्यध्वम् अशाठयिष्ये अशाठयिष्यावहि अशाठयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। अग्रे अस्ति श्वठ इत्यपि अस्ति खलु।
अतः तदेव अत्र उपधा वृद्धिः अतोपधायाः इत्यनेन स्मर्तव्यः। अतः लटि परस्मैपदपक्षे अत्र रूपाणि भवन्ति श्वाठयति श्वाठयत्तः श्वाठयन्ति श्वाठयसि श्वाठयत्थः श्वाठयथ श्वाठयामि श्वाठयावः श्वाठयामः। आत्मनेपदपक्षे श्वाठयते श्वाठयेते श्वाठयन्ते श्वाठयसे श्वाठयेथे श्वाठयध्वे श्वाठये श्वाठयावहे श्वाठयामहे। लिटि परस्मैपदे श्वाठयाञ्चकार श्वाठयाञ्चक्रतुः श्वाठयाञ्चक्रुः श्वाठयान् चकर्थ श्वाठयाञ्चकृद्धुः श्वाठयाञ्चक्र श्वाठयाञ्चकार श्वाठयाञ्चकर श्वाठयाञ्चकृव श्वाठयाञ्चकृम। भुवः अनुप्रयोगे श्वाठयां बभूव श्वाठयां बभूवतुः श्वाठयां बभूवुः श्वाठयां बभूविथ श्वाठयां बभूवत्थुः श्वाठयां बभूव श्वाठयां बभूव श्वाठयां बभूविव श्वाठयां बभूविम। असः अनुप्रयोगे श्वाठयामास श्वाठयामासतुः श्वाठयामासुः श्वाठयामासिथ श्वाठयामासथुः श्वाठयामास श्वाठयामास श्वाठयामासिव श्वाठयामासिम। ततः आत्मनेपदपक्षे श्वाठयाञ्चक्रे श्वाठयाञ्चक्राते श्वाठयाञ्चक्रिरे श्वाठयाञ्चकृषे श्वाठयाञ्चक्राथे श्वाठयाञ्चकृषे श्वाठयाञ्चक्राथे श्वाठयाञ्चकृड्वे श्वाठयाञ्चक्रे श्वाठयाञ्चकृवहे श्वाठयाञ्चक्रिमहे इति लिट्। लुटि परस्मैपदपक्षे श्वाठयिता श्वाठयितारौ श्वाठयितारः श्वाठयितासि श्वाठयितास्थः श्वाठयितास्था श्वाठयितास्मः श्वाठयितास्मि श्वाठयितास्वः श्वाठयितास्मः। एवं खलु। तदनन्तरम् आत्मनेपदपक्षे श्वाठयिषा श्वाठयिता श्वाठयितारः श्वाठयितारः श्वाठयितारौ श्वाठयितारः श्वाठयितासे श्वाठयितासाथे श्वाठयिताध्वे श्वाठयिताहे श्वाठयितास्वहे श्वाठयितास्महे। ततः लृट् परस्मैपदपक्षे श्वाठयिष्यति श्वाठयिष्यत्तः श्वाठयिष्यन्ति श्वाठयिष्यसि श्वाठयिष्यत्थः श्वाठयिष्यथ श्वाठयिष्ये श्वाठयिष्यावहे श्वाठयिष्यामहे। एवं खलु। इति लृटः रूपाणि। लुटि परस्मैपदपक्षे श्वाठयतु श्वाठयतात् श्वाठयेतां श्वाठयन्तु श्वाठय श्वाठयतात् श्वाठयतं श्वाठयत श्वाठयतु नैव मध्यमपुरुषे पुनः वदामि श्वाठयस्व श्वाठयेथां श्वाठयध्वं श्वाठयै पुनः वदामि श्वाठय श्वाठयतात् श्वाठयतं श्वाठयत श्वाठयानि श्वाठयाव श्वाठयाम। आत्मनेपदपक्षे श्वाठयतां श्वाठयेतां श्वाठयन्तां श्वाठयस्व श्वाठयेथां श्वाठयध्वं श्वाठयै श्वाठयावहै श्वाठयामहै। लङि परस्मैपदपक्षे अश्वाठयत् अश्वाठयताम् अश्वाठयन् अश्वाठयः अश्वाठयतम् अश्वाठयत अश्वाठयम् अश्वाठयाव अश्वाठयाम। आत्मनेपदपक्षे अश्वाठयत अश्वाठयेताम् अश्वाठयन्त अश्वाठयथाः अश्वाठयेथाम् अश्वाठयध्वम् अश्वाठये अश्वाठयावहि अश्वाठयामहि। विधिलिङि परस्मैपदपक्षे श्वाठयेत् श्वाठयेतां श्वाठयेयुः श्वाठयेः श्वाठयेतं श्वाठयेत श्वाठयेयं श्वाठयेव श्वाठयेम। एवं खलु। ततः आत्मनेपदपक्षे श्वाठयेत श्वाठयेयातां श्वाठयेरन्
श्वाठयेथाः श्वाठयेयाथां श्वाठयेध्वं श्वाठयेय श्वाठयेवहि श्वाठयेमहि। ततः अग्रे आशीर्लिङ्गि परस्मैपदपक्षे श्वाठ्यात् श्वाठ्यास्तां श्वाठ्यासुः श्वाठ्याः श्वाठ्यास्तं श्वाठ्यास्ता श्वाठ्यासं श्वाठ्यास्व श्वाठ्यास्म। आत्मनेपदपक्षे श्वाठैषीष्ट श्वाठैषीयास्तां श्वाठैषीरन् श्वाठैषीष्ठाः श्वाठैषीयास्थां श्वाठैषीढ्वं श्वाठैषीय श्वाठैषीवहि श्वाठैषीमहि। ततः लङि परस्मैपदपक्षे नैव लुङ् अस्ति अधुना अशश्वठत् अशश्वठताम् अशश्वठन् अशश्वठः अशश्वठतम् अशश्वठत अशश्वठम् अशश्वठाव अशश्वठाम। आत्मनेपदपक्षे अशश्वठत अशश्वठताम् अशश्वठन्त अशश्वठथाः अशश्वठथाम् अशश्वठध्वम् अशश्वठे अशश्वठावहि अशश्वठामहि इति लुङि। लृङि अश्वाठयिष्यत् अश्वाठयिष्यताम् अश्वाठयिष्यन् अश्वाठयिष्यः अश्वाठयिष्यतम् अश्वाठयिष्यत अश्वाठयिष्यम् अश्वाठयिष्याव अश्वाठयिष्याम। आत्मनेपदपक्षे अश्वाठयिष्यत अश्वाठयिष्येताम् अश्वाठयिष्यन्त अश्वाठयिष्यथाः अश्वाठयिष्येथाम् अश्वाठयिष्यध्वम् अश्वाठयिष्ये अश्वाठयिष्यावहि अश्वाठयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। श्वठि इत्येके इत्यपि उक्तम्। इदित्वेनापि अत्र रूपाणि पठ्यन्ते। इदित्वेन रूपाणि चेत् तर्हि इदित्करणं णिज्विकल्पार्थम् इति पूर्ववत् अत्र स्मर्तव्यम्। एवं खलु? अतः रूपाणि वदामः। लटि श्वण्ठयति इदित्वान्नुं श्वण्ठयति श्वण्ठयतः श्वण्ठयन्ति श्वण्ठयसि श्वण्ठयथः श्वण्ठयथ श्वण्ठयामि श्वण्ठयावः श्वण्ठयामः। आत्मनेपदपक्षे श्वण्ठयते श्वण्ठयेते श्वण्ठयन्ते श्वण्ठयसे श्वण्ठयेथे श्वण्ठयध्वे श्वण्ठये श्वण्ठयावहे श्वण्ठयामहे। लिटि परस्मैपदपक्षे श्वण्ठयान् चकार श्वण्ठयान् चक्रतुः श्वण्ठयान् चक्रुः श्वण्ठयान् चक्र नैव श्वण्ठयान् चकर्थ श्वण्ठयान् चक्रतुः श्वण्ठयान् चक्र श्वण्ठयान् चकार श्वण्ठयान् चकर श्वण्ठयान् चक्रुव श्वण्ठयान् चक्रुम। भुवः अनुप्रयोगे श्वण्ठयां बभूव श्वण्ठयां बभूवतुः श्वण्ठयां बभूवुः श्वण्ठयां बभूविथ श्वण्ठयां बभूवथुः श्वण्ठयां बभूव श्वण्ठयां बभूव श्वण्ठयां बभूविव श्वण्ठयां बभूविम। असः अनुप्रयोगे श्वण्ठयामास श्वण्ठयामासतुः श्वण्ठयामासुः श्वण्ठयामासिथ श्वण्ठयामासथुः श्वण्ठयामासथ श्वण्ठयामास श्वण्ठयामासिव श्वण्ठयामासिम श्वण्ठयामासिव श्वण्ठयामासिम। लुटि परस्मैपदपक्षे श्वण्ठयिता श्वण्ठयितारौ श्वण्ठयितारः श्वण्ठयितासि श्वण्ठयितास्थः श्वण्ठयितास्थः श्वण्ठयितास्मि श्वण्ठयितास्वः श्वण्ठयितास्मः। आत्मनेपदपक्षे श्वण्ठयिता श्वण्ठयितारौ श्वण्ठयितारः श्वण्ठयितासे श्वण्ठयितासाथे श्वण्ठयिताध्वे श्वण्ठयिताहे श्वण्ठयितास्वहे श्वण्ठयितास्महे। लृट्लकारे परस्मैपदपक्षे श्वण्ठयिष्यति श्वण्ठयिष्यतः श्वण्ठयिष्यन्ति श्वण्ठयिष्यसि श्वण्ठयिष्यथः श्वण्ठयिष्यथ श्वण्ठयिष्यामि श्वण्ठयिष्यावः श्वण्ठयिष्यामः। ततः आत्मनेपदपक्षे लृटि श्वण्ठयिष्यते श्वण्ठयिष्येते श्वण्ठयिष्यन्ते
श्वण्ठयिष्यसे श्वण्ठयिष्येथे श्वण्ठयिष्यध्वे श्वण्ठयिष्ये श्वण्ठयिष्यावहे श्वण्ठयिष्यामहे इति लृट्लकारस्य रूपाणि भवन्ति। तत्र लोटः आरभ्यरूपाणि वयम् अग्रिमे पाठे वदिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जनैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे षष्ठः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।